ॐ अपर्णायै नमः ॐ ब्राह्म्यै नमः ॐ आर्यायै नमः ॐ दुर्गायै नमः ॐ गिरिजायै नमः ॐ आद्यायै नमः ॐ दाक्षायण्यै नमः ॐ त्रिनेत्रायै नमः ॐ चण्डिकायै नमः ॐ महातपायै नमः ॐ अम्बिकायै नमः ॐ सुन्दर्यै नमः ॐ शर्वाण्यै नमः ॐ निर्मलायै नमः ॐ रुद्राण्यै नमः ॐ महादेव्यै नमः ॐ शिवायै नमः ॐ भक्तरक्षायै नमः ॐ भवान्यै नमः ॐ कुमार्यै नमः ॐ ईश्वर्यै नमः ॐ कन्यायै नमः ॐ उमायै नमः ॐ युवत्यै नमः ॐ गौर्यै नमः ॐ प्रौढायै नमः ॐ काल्यै नमः अमेयायै नमः ॐ हेमवत्यै नमः ॐ विक्रमायै नमः ॐ कम्बुकण्ठ्यै नमः ॐ सर्ववेद्यायै नमः ॐ कान्तायै नमः ॐ श्यामाङ्गायै नमः ॐ कदम्बवसंस्थिताय नमः ॐ कालज्ञायै नमः ॐ महासौन्दर्याय नमः ॐ शङ्करप्रियायै नमः ॐ महामुक्तिप्रदायै नमः ॐ सर्ववाहनवाहनायै नमः ॐ अलक्ष्मीविनाशिन्यै नमः ॐ सर्वशास्त्रमयै नमः ॐ भक्तानां मङ्गलप्रदाय नमः ॐ सर्वासुरविनाशायै नमः ॐ परमात्मप्रियायै नमः ॐ सर्वास्त्रधारिण्यै नमः ॐ परशिवप्रियायै नमः ॐ शकरप्रियाय नमः ॐ विष्णुशक्त्यै नमः ॐ सुगन्धूपसम्प्रीताय नमः ॐ शिशक्त्यै नमः ॐ सौगन्धिकलसत्कचाय नमः ॐ ब्रह्मशक्त्यै नमः ॐ सत्यायै नमः ॐ आदिशक्त्यै नमः ॐ सत्यानन्दस्वरूपिण्यै नमः ॐ महाशक्त्यै नमः ॐ शम्भुपत्न्यै नमः ॐ सर्वलोकवशङ्कर्यै नमः ॐ सदायै नमः ॐ सर्वराजवशङ्कर्यै नमः ॐ सर्वविद्यायै नमः ॐ सर्वाभीष्टप्रदायै नमः ॐ सूक्ष्माङ्ग्यै नमः ॐ सर्वविद्याप्रदायै नमः ॐ सर्वागमस्वरूपायै नमः ॐ सदाशिवमनःप्रियायै नमः ॐ शरणागतरक्षण्यै नमः ओम नित्य यवनाय नमः ओम शीघ्र सिद्धिदाय नमः ओम लावण्य निधय नमः ओम साधु सेव्याय नमः ओम भक्त रक्षाय नमः ओम साधु गमाय नमः ओम कामकोटि पीठस्थाय नमः ओम साध्व्यै नमः ओम वांछितार्थदाय नमः ॐ सागराय नमः ॐ चन्द्रवदनायै नमः ॐ शारदायै नमः ॐ गुणप्रियायै नमः ॐ शीघ्रगामिन्यै नमः ॐ पुण्यस्वरूपिण्यै नमः ॐ बालायै नमः ॐ दयाधारायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ दयारूपाय नमः ॐ सर्वपालिन्यै नमः ॐ कलशहस्तायै नमः ॐ मेधायै नमः ॐ विष्णुसहोदर्यै नमः ॐ मधुदैत्यविनाशिन्यै नमः ॐ अनन्तायै नमः ॐ ज्ञानस्वरूपिण्यै नमः ॐ आराध्यायै नमः ॐ शम्भुवनितायै नमः ॐ योगायै नमः ॐ शतक्रतुवरप्रदाय नमः ॐ हरप्रियायै नमः ॐ विमलायै नमः ॐ क्रियायै नमः ॐ ज्ञानायै नमः ॐ भक्तमनोह्लादिन्यै नमः ॐ आनन्दपूरिताय नमः ॐ मङ्गलाय नमः ॐ मञ्जुलायै नमः ॐ महामङ्गलनायिकायै नमः ॐ ब्रह्मचारिण्यै नमः